प्राणवः श्रोतोदृष्टिलक्षण प्रदुष्टानां तु खल्वेषाम् इदं विशेषविज्ञानं भवति तद्यथा अतिसृष्टम् अतिबद्धं कुपितमल्पाल्पमभीक्ष्णं वा सशब्दशूलमुच्छ्वसन्तं दृष्ट्वा प्राणवहान्यस्य श्रोतांसि प्रदुष्टानीति विद्यात्. If you split this, प्रदुष्टानां तु खलु येषाम् इदं विशेषविज्ञानं भवति तत् यथा अतिसृष्टम् अतिबद्धं कुपितम् अल्पम् अभीक्ष्णं वा सशब्दशूलम् उच्छ्वसन्तं दृष्ट्वा प्राणवहानि अस्य श्रोतांसि प्रदुष्टानि इति विद्यात्. चरक विमान 5th chapter.